चतुर्थ सर्गः लङ्कापुरी परिभ्रमणम्। स निर्जित्य पुरीं श्रेष्ठां लङ्कां तां कामरूपिणीं विक्रमेण महातेजाः हनुमान् कपिसत्तमः अद्वारेण महाबाहुः प्राकारमभिपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितं करः चक्रेतपादं सव्यं च शत्रूणां सतु मूर्धनि प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितं ततस्तु तां पुरीं रम्यां लङ्कामभिययौ कपिः हसितोत्कृष्टनिनदैः तूर्यघोषपुरस्सरैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेघैः पुरी रम्या बभासे द्यौरिवाम्बुधैः प्रजज्वाल तदा लङ्का रक्षो गणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषिता तां चित्रमाल्याभरणां कपिराजहितं करः राघवात्तं चरन् श्रीमान् ददर्श चननन्द च भवनाद्भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावमधुरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्चीनिनदं नोपुराणां च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम् आस्फोटितनिनादांश्च क्ष्वेलितांश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु धानान् ददर्शसः रावणस्तव संयुक्तां गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो बलं महत् ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घादिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जां न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः ध्वजीन् पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टसाशनिधारिणः क्षेपनीपाशहस्तांश्च ददर्श स महाकपिः श्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तां यथा स्वैरगतान् बहून् तीक्ष्णशूलाधरांश्चैव वज्रिनश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः सतदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतं साभिः परिधाभिरलङ्कृतं प्राकारावृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिहेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः भूषितं रुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैः यातु धानैः सहस्रशः राक्षसाधिपतेर्गुप्तम् आविवेश महाकपिः स हेमजाम्बूनदचक्रवालं
महार्हमुक्तामणिभूषितान्तं परार्ध्यकालागरुचन्दनाक्तं स रावणान्तः पुरमाविवेश। इत्याश्रे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 4th सर्गः।